ॐ भविष्यति न संदेह पुत्रपौत्रादिकं सुखम् इदं प्रजपितं स्तोत्रं पठितं श्रावितं श्रुतं व्याकृतं चर्चितं ध्यातं विमृष्टमभिवन्दितम् इहामुत्र च विश्वेषां विश्वैश्वर्यप्रदायक स्वच्छन्दचारिणा पेशयेण सन्धार्यते स्तवः स रक्ष्यते शिवोद्भूतैर्गणैरत्यष्टकोटिभिः लिखितं पुस्तकस्तोत्रं मन्त्रभूतं प्रपूजयेत् तत्र सर्वोत्तमा लक्ष्मीः सन्निधत्ते निरन्तरम् दानैरशेषैरखिलैर्व्रतैश्च तीर्थैरशेषैरखिलैर्मखैश्च न तत्फलं विन्दति यद्गणेशसहस्रनामस्मरणेन सत्यः ये तन्नाम्नां सहस्रं पठति दिनमणौ प्रत्यहं प्रोज्जिहाणे सायं मध्यन्दिने वा त्रिश्रवणमथवा सन्ततं वाजनो यः सा स्यादैश्वर्यधुर्यः प्रभवतीव च सांकीर्तिमुच्चैस्तनोति दारिद्र्यं हन्ति विश्वं वशयति सुचिरं वर्धते पुत्रपौत्रैः अकिञ्चनोऽप्येकचित्तो नियतो नियतासनः प्रजपंश्चतुरो मासान् गणेशार्चन ततपरः दरिद्रतान् समुन्मूल्य सप्तजन्मानुगामपि लभते महतीं लक्ष्मीमित्याज्ञा पारमेश्वरी आयुष्यं वीतरोगं कुलमतिविमलं सम्पदश्चार्तिनाशः कीर्तिर्नित्यावदाता भवति खलु न वा कान्तिरव्याजभव्या पुत्राः सन्तः कलत्रं गुणवदभिमतं यद्यदन्यच्च तत्त नित्यं यः स्तोत्रमेतत् पठति गणपतेस्तस्य हस्ते समस्तम् गणञ्जयो गणपतिर्हेरम्बोधरणीधरः महागणपतिर्बुद्धिप्रियः क्षिप्पप्रसादनः अमोघसिद्धिरमृतमन्त्रश्चिन्तामणिर्निधिः सुमङ्गलो बीजमाशापूरको वरदः कलः काश्यपो नन्दनो वाचा सिद्धो युन्निर्विनायक मोदकैरेभिरत्रैकविंशत्यानामभिः पुमान् उपायनं ददेद्भक्त्या मत्प्रसादं चिकीर्षति वत्सरन् विघ्नराजफलसतथ्यमिष्टार्थसिद्धये यः सौतिमद्गतमनाममाराधन तत्परः स्तुतो नाम्ना सहस्रेण तेनाहन्नात्र संशयः नमो नमः सुरवरपूजिताङ्ग्रये नमो नमो निरुपममङ्गलात्मने नमो नमो विपुलदयैकसिद्धये नमो नमः करिकलभाननायते किङ्किणी गणरचितचरणा प्रकटितगुरुमितचारुकरणा मदजललहरी कनककपोलः शमयतु गुरुतुङ्गलपदिमुने इति श्रीगणेशपुरारिहोपासनाखण्डे ईश्वर गणेश संवादो गणेश सहस्रनामस्तुतं नामतु चत्वारिंशोऽभये
परकृत्य प्रशमनं परचक्रप्रमर्दनं संग्राममार्गे सवेशामिदमेकं जयावहम् सर्ववन्ध्यत्वदोषघ्नं गर्भरक्षैककारणम् पठ्यते प्रत्यह यत्र स्तोत्रं गणपतेरिदम् देशे तत्र न दुर्भिक्षमितयो दुरितानि च न तद्गेहं जहाति श्रीर्यत्रायं जप्यते स्तवः क्षयकुष्ठप्रमेहार्षभगन्धरविषूचिकाः गुल्मं प्लीहानमशमानमतिसारं महोदरम् कासंश्वासमुदावर्तं शूलं शोफ्रामयोदरम् शिरोरोगं वमिन्हिक्कान् गण्डमालामरोचकम् वातपित्तकफद्वन्द्वत्रिदोषजनितज्वरम् आगन्तु विषमं शीतमुष्णं चैकाहिकादिकम् इत्याद्युक्तमनुक्तं वारोगदोषादिसम्भवम् सर्वं प्रशमयत्याशु स्तोत्रस्यास्य सकृज्जपः प्राप्यते कस्य जपात् सिद्धिः स्त्रीशूद्रैः पतितैरपि सहस्रनाम मन्त्रोकयं जपितव्यः शुभाप्तये महागणापतेः स्तोत्रं सकामः प्रजपन्निधुम् इज्जया सकलान् भोगानुपभुज्येह पार्थिवान् मनोरथफलैर्दिव्यैर्व्योमयानैर्मनोरमैः चन्द्रेन्द्रभास्करोपेन्द्रब्रह्म शर्वादिसद्मसु कामरूपः कामगतिः कामदः कामदेश्वरः भुक्त्वा यथेप्सितान् भोगानभीष्टैः सह बन्धुभिः गणेशानुचरो भूत्वा गणो गणपतिप्रियः नन्दीश्वरादिसानन्दैर्नन्दितः सकलैर्गणैः शिवाभ्यां कृपया पुत्रनिर्विशेषं च लालितः शिवभक्तः पूर्णकामो गणेश्वरवरात् पुनः जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते निष्कामस्तु जपन्नित्यं भक्त्या विघ्नेश तत्परः योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंयुतः निरन्तरे निराबाधे परमानन्दसंज्ञिते विश्वोत्तीर्णे परे पूर्णे पुनरावृत्तिवर्जिते लीनो वैनायके धाम्नि रमते नित्यनिर्वृते यो नामभिर्हुतेर्तद्दैः पूजयेदर्चयेदन्नरः राजानो वश्यतां यान्ति रिपवो यान्ति दासता तस्य सिद्ध्यन्ति मन्त्राणां दुर्लभाश्चेष्टसिद्धयः मूलमन्त्रादपि स्तोत्रमिदं प्रियतमं मम नभस्ये मासि शुक्लायां चतुर्थ्यां मम जन्मनि दूर्वाभिर्नामभिः पूजान्तर्पणं विधवच्चरी कश्वर्ते विविशेषे अपुरयार्भदिति संयतः तस्येप्सितं धरं धान्यमैश्वर्यलूं विजयो यशः
निर्णेता चतुष्षष्टिकलानिधिः अष्टषष्टिमहातीर्थक्षेत्रभैरवन्दित चतुर्नवति मन्त्रात्मा गण्डवत्यधिकप्रभुः शतानन्द हि शततृतीय शतपत्रायते क्षणा शतानीकाः शतमख शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषण सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपाते सहस्रनाम संस्तुत्यः सहस्राक्षबलापः दशसाहस्रफणिभृत्फणिराजकृतासनः अष्टाशीतिसहस्राद्यमहर्षिस्तोत्रपाठितकः लक्षाधारः प्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षाणां जीवानां देहसंसृततः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशु निर्मलः शिवोद्भवाद्यष्टकोटिवैनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणीप्रणतपादुकः अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः अनन्तनामानन्त श्रीरनन्तो जननन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसनस्तुतः इति वैनायकं नाम्नां सहस्रमिदमीरितम् इदं ब्राह्मे मुहूर्ते यः पठति प्रत्यहं नरः करस्थन्तस्य सकलमैहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्ति सौभाग्यमभिरूपता सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्संवरणं विश्वसंवादो वेदपाटवं सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् ओजस्तेजः कुलनशीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वासता तथा धनधान्यादिवृद्धिश्च सकृदस्य जपात् भवेत् वश्यं चतुर्विधं विश्वं जपादस्य प्रजायते राज्ञो राजकलत्रस्य राजपत्रस्य मन्त्रिणः जप्यते यस्य वश्यार्थे सदासस्तस्य जायते धर्मार्थकाममोक्षाणामनायासेन साधनं शाकिनीडाकिनीरक्षो यक्षग्रहभयापहम् साम्राज्यसुखदं सर्वसपत्नमदमर्दनमन् समस्तकलहध्वंसि दग्धिबीजप्ररोहणन् दुःस्वप्नशमनं क्रुद्धस्वामिचित्तप्रजालनं दोत्वक्ताश्नमहासिद्धितिकालज्ञानकरन् सप्तच्छन्दो निधिः सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः
सप्तच्छन्दो मोदमदाः सप्तच्छन्दो मखप्रभुः अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारे अष्टाङ्गयोगफलभृदष्टपत्राम्बुजासनः अष्टशक्तिसमान श्रीरष्टैश्वर्यप्रवर्धनः अष्टपीठोपपीठ श्रीरष्टमातृसमावृतकाः अष्टभैरवसेव्यो चष्टवसुवन्द्यो चष्टमूर्तिभृ अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यः विह प्रियः अष्टश्रीरष्टसाम श्रीरष्टैश्वर्यप्रदायकः नवनागासनाध्यासी नवनित्यनुशासितकः नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनाथमहानाथो नवनागविभूषितकः नवनारायणस्तुल्यो नवदुर्गानिषेवितः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशाभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशमहारुद्रैः स्तुतश्चैकादशाक्षरः द्वादशद्विदशाष्टादिदोर्दण्डास्त्रनिकेतनः त्रयोदशाभिधा भिन्नो विश्वे देवाधिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दशमनो प्रभुः चतुर्दशाद्य विद्याराध्यश्चतुर्दशा जगत्पतिः साम पञ्चदश पञ्चदशी शीतांशु निर्मलः तिथि पञ्चदशाकारस्तिथ्या पञ्चदशार्चितक कोडशाधारनिलयः गोडशस्वरमातृकक गोडशान्तपदावासः गोडशेन्दुकलात्मकत् कला सप्तदशी सप्तदश सप्तदशाक्षरः अष्टादश दीपपतिरष्टादश पुराणकृत् अष्टादशौष्टी सृष्टिरष्टादश विधिस्मतक अष्टादश लिपिव्यष्टिसमष्टितानकोविदः अष्टादशान्नसम्पत्तिरष्टादश विजातिकृत् एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशत्लपुरुषः सप्तविंशतितारेशः सफुदहिंशतियोगकृत् दिवात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाह्रदग अट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलात्मकः पञ्चाशद्विष्णुशक्तिशः पञ्चाशन्मातृकालयः दिपि पञ्चाशद्वपुरश्रेणी विशष्कच्छरसंशयः पञ्चाशदक्षरे श्रीरी पञ्चाशद्रुकविग्रहः चतुरषष्टिमहासुक्तिर्विंलवन्दिकत नमदीतो न पञ्चाशन्मरध्वजो
मधुर्कनिवर्कनः राहुर्मन्दः कविर्जीवो बुधो भौद्मः शशिरविः कालः सृष्टिः स्थितिर्विश्वं स्थावरं जङ्गमं जगत् भूरापोऽग्निर्मरुद्योमाहङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदा शिवः त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः सिद्धविद्याधरा भूता मनुष्याः पशवः खगा समुद्राः सरितः शैला भूतं भव्यं भवोद्भव सांख्यं पातञ्जलयोगं पुराणानि श्रुतिः स्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम् वैखानसं भागवतं मानुषं पाञ्चरात्रकं शैवं पाशुपतं कालामुखं भैरवशासनम् शाक्तं वैनायकं सौरं जैनमार्हतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनम् बन्धो मोक्षः सुखं भोगो योगः सत्यमनुर्महान् स्वस्ति हुं फट् स्वधा स्वाहा श्रौषट् वौषट् वषण् नमः ज्ञानं विज्ञानमानन्दो बोधः संवित् समोचत समः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरेकवीर एकोकनेकस्वरूपपृक् विरूपो द्विभुजो द्यक्षो द्विरदो द्विपरक्षकः वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगग त्रिधा मातृकरस्त्रेता त्रिवर्गः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तक चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्तमः पञ्चाधारः पञ्चवर्ण पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवमातृगः पञ्चब्रह्ममयस्तूर्तिः पञ्चावरणवारितग पञ्चभक्षप्रियः पञ्चबाणः पञ्चशिखात्मकः वट्कोणपीठो गच्चक्रधामा गर्ग्रन्थिभेदकः खडङ्गट्वान्तविध्वंसि कडङ्गुलमहाह्रदग् षण्मुखहलङ्मुखभ्राता लट्टिशक्तिपरिवारितग् खड्वैरिवर्गविध्वंसि कडूर्मिभयभञ्जन घट्तर्कदूरहलत्कर्म घट्गुणहलद्रसाशयः सप्तपातालचरणः सप्तजेतोरुमण्डनः सप्तस्वर्णो गमुकुतः सप्तसत्तिवरत्पदः सप्ताङ्गराजसुखदः सप्तर्षिगणमण्डितः
नित्यानन्दकरी वराधयकरी सौन्दर्यनप्माकरी निर्घोपाखिलघोरपावनकरी प्रत्यक्षमाहेश्वरी भ्रूक्षेपदत्तलक्ष्मी को भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्रिमदमत्तो मनोमयः मेखलाहीश्वरो मन्दगतिर्मन्दनिभेक्षणः महाबलो महावीर्यो महाप्राणो महामनाहे यज्ञोपतिर्ज्ञगोप्ता यज्ञोफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणाचितक राजरक्षाकरो रत्नगर्भो राजसुखप्रदः लक्षो लक्षपतिर्लक्षो लयस्थो लड्डुकप्रियः लासप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रिवज्रनिवारणः विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः सप्तब्रह्म समप्राप्य शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयः शरण्यः शम्बरेश्वरः गुडदुकुसुमस्रग्वीरुणडाधारः गडक्षरः संसारवैद्यः सर्वरूह सर्वभेषज भेषजम् सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदकः सिन्दूरितमहाकुम्भसदसद्भक्तिदायकः साक्षी समुद्रमथनः स्वयं वेद्यः स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पसामगानरतगः सुखी हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभुक् हव्यं हुतप्रियो हृष्टो हृल्लेखामन्त्रमध्यग दाशेत्राधिपः क्षमा भर्ता क्षमा क्षमपरायणः क्षिपक्षेमकरः क्षेमानन्दः क्षोणीसुरद्रुमः धर्मप्रदो कर्धदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौप्रदः
सिद्धादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भोरुष्टचित्तप्रसादनः पराविचारशमनो दुःखः बन्धमोक्षदः लवस्त्रुटियः कलाकाष्ठानिमेषस्तत्परक्षण घटीमुहूर्तः प्रहरो दिवानक्तमहर्निशम् पेक्षो मासर्त्वयनाब्दयुगं कल्पो महालय राशिस्तारातिथिर्योगो बारहतर्मंशकम् लग्नं घोरातलचक्रं मीरुः सप्तर्षि ध्रुवः